हरिः ओम सन्नो देवीरविष्टय आपो भवन्तु मीतये सञ्जोरभिसरबन्धुनाः रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्ति पराजनं परतर रामस्य दास्योऽस्महम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरुत्यमुख्यं श्रीरामदूतं शरणं प्रपद्ये गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। ध्यानं समर्पयामि। गन्धर्वस्वाभ्यशवावसुः परिदोधाद् विश्वस्यानिष्ठैः जजमानस्य परिधीर्यसग्निरीडईरिताः। सद्गुरु साईनाथ देवताभ्यो नमः। चन्दनं समर्पयामि। चन्दनस्योपरक्षतान् समर्पयामि। अहिरिव भोगैः प्रजेति बाहुञ्जायाहेतिं परिबाधमानः हस्तघ्नोऽभ्यशवावयूनान् निपितवान् पुमान् पुमाकुसंवरिपाद् विश्वदाः नानापरिमलसौभाग्यद्रव्याणि समर्पयामि। ओखतीः प्रतिमोदध्वं भगवतीः परशुवरीः अशवा इव सजितवरिर्पीरुदाः पारयिष्णवाः माल्यादीनि सुगन्धिनि मालत्यादीनि वै प्रभो मया नीतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। सद्गुरु साईनाथ देवताभ्यो नमः। सकल पूजा परिपूर्णार्थे ऋतुकालोद्भव पुष्पं समर्पयामि। अथ नैवेद्यं निवेदयामि।